ॐ श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहृदिमन्तोष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरान् पूर्वार्धे कथिताः सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्तप्रकरणं पठन्तः स्मः। तिङन्ते तत्र अदादिप्रकरणस्य अस्माकं क्रमे गतपाठः अन्तिमः पाठः षोडशः पाठः प्रवृत्तः। अस्मिन् पाठे आदौ तावत् षष्टिस्वप्ने इति धातोः रूपाणि दृष्टानि। सस्तिसस्तः ससन्ति इत्यादीनि नैव सन्ति सन्तः संस्तन्ति इत्यादीनि दृष्टानि। ततः बहूनां समवाये द्वयोः संयोगसंज्ञा न इति सिद्धान्तमाश्रित्य अथवा इति मतमाश्रित्य तत्र स्कोः संयोगाद्योरन्ते च इति लोपाभावात् संस्ति संस्थः संस्तन्ति इत्येके मन्वते, अतः तेषाम् अनुसारेण रूपाणि भवन्ति इति पठितं। ततः वशकान्तौ इति धातुः पठितः। कान्तिः नाम अत्र इच्छा। वष्टि उष्टः उशन्ति वक्षि उष्टः उवाच ऊषतुः वशिता वष्टु उष्टात् उष्टाम् उड्ढि अबट् औष्णाम् औषन् अवशम् उष्याताम् उष्यास्ताम् अवाशीत् अवशीत् इति विशेषोपेतानि रूपाणि समग्राणि अपि वशधातोः अस्माभिः दृष्टानि। गणसूत्रं चरकरीतं च, चरकरीतम् इति प्राचां संज्ञा यङ्लुगन्तस्य भवति। अतः यङ्लुगन्ताः सर्वेपि धातवः अदादिगणे पठनीयाः इति किञ्चित् अत्र उक्तं। तस्मात् यथा अधिप्रभृतिभ्यः शपः इत्यादिभिः इत्यनेन तत्र शपः लुग् भवति स्म, तद्वत् अग्रे अपि अस्य लुग् विधानम् अस्माभिः स्मर्तव्यं भविष्यति यङ्लुगन्तप्रकरणे। ततः ह्नुम् अपनयने इति अन्तिमः धातुः अस्य गणस्य अस्माभिः पठितः। तत्र नाम ह्नुते जुह्नुवे ह्नुवीत ह्नोशीष्ट अह्नोष्ट इत्यादि विशेषोपेतानि सर्वाणि अपि रूपाणि अस्माभिः अस्य धातोः दृष्टानि। एवञ्च तिङन्ते अदादिप्रकरणम् अस्माभिः गते पाठे उपसंहृतम्। अस्य षोडशः पाठः च सम्पन्नः। अधुना तावत् अस्माकं क्रमे तत्र जुहोत्यादिगणस्य आरम्भः भवति, जुहोत्यादिप्रकरणस्य आरम्भः भवति। तत्र आदौ तावत् प्रथमः गणः अस्माभिः पठितः भ्वादिगणः शब्दिकरणः। द्वितीयः गणः अस्माभिः पठितः अदादिगणः अथवा अदादिप्रकरणं, सः च गणः लुग्विकरणः। तृतीयः गणः अधुना आरभ्यते जुहोत्यादिगणः अथवा जुहोत्यादिप्रकरणम्। तत्र व्याख्याता कथयति अथ श्लुविकरणा धातवो निरूप्यन्ते इति। श्लुविकरणः नाम अत्र शपः श्लुः भवति। श्लुः अपि अदर्शनविशेषस्य एव काचित् संज्ञा भवति, लोपस्य एव नामान्तरं भवति इति अस्माभिः प्रत्ययस्य लुक् श्लुलुपः इत्यत्र पठितं। परन्तु पृथक् संज्ञाकरणे तु श्लौ इत्यादीनि अन्यान्यपि प्रयोजनानि भवन्ति, यानि च अधुना अस्माभिः अत्र युगपद एव अनुपदमेव यानि प्रयोजनानि अस्माभिः इह पठिष्यन्ते। समीचीनम्। अस्तु, ततः अधुना अग्रे ग्रन्थे उपरि किमुक्तं मूले अथ तिङन्ते जुहोत्यादिप्रकरणम्। एवञ्च जुहोत्यादिप्रकरणस्य प्रथमः एषः पाठः अस्माकं क्रमे आरब्धो भवति।
समीचीनं। तत्र व्याख्याता कथयति हुदानादनयोः इति। मूले उक्तं खलु हुदानादनयोः इति 83उत्तरसहस्रतमः धातुः एषः भवति। दाने अदने चेत्यर्थः। अदनं नाम भक्षणम्। अधभक्षणे इति धातुः पूर्वं पठितः खलु, एवं किल। अतः दाने अदने च अर्थे अयं धातुः भवति। सम्यक्। तत्र मूले उक्तम् आदाने च इत्येके, नाम केचन जनाः अयं धातुः आदानार्थपरकः अपि भवति। दानम् इत्येतस्य एतस्मात् भिन्नार्थः भवति आदानम् इत्येतस्य। दानं नाम कस्यचित् वस्तुनः कस्यचित् कृते समर्पणम्, आदानं नाम तस्य ग्रहणम्। अतः आदानम् इत्यपि एकं नाम इति केचन अस्य एवमपि अर्थं कथयन्ति। प्रीणने अपि इति भाष्यं कथयति। तृतीया च होश्छन्दसि इति सूत्रस्थम् इति शेषः। नाम तृतीया च होश्छन्दसि इति इत्येतस्मिन् सूत्रे भाष्ये प्रीणनार्थः अपि अस्य धातोः स्वीकृतः वर्तते इत्यपि कश्चन विशेषः अत्र अस्ति। सम्यक्। कथयति अग्रे, ननु यदि दानम् इह प्रसिद्धं विवक्षितं तर्हि ब्राह्मणाय गान् ददाति इत्यत्र जुहोतीत्यपि प्रयोगः स्यात्। ब्राह्मणाय गान् जुहोति स्यात् इत्यत आह दानञ्चेह प्रक्षेपः इति। दानञ्च इह प्रक्षेपः इति कथयति। नाम दानार्थस्तु प्रक्षिप्तः वर्तते इति भाति। एवं खलु। नाम दानम् इह प्रक्षेपः इति खलु उच्यमानं वर्तते ग्रन्थकारेण एव स्वयं। नाम अयम् अर्थः यः वर्तते सः नैव दानम् एव प्रक्षेपः। नाम दानार्थस्य प्रक्षेपः इति न, तथा न। पाणिनिना तु दानादनयोः इति वा अथवा अर्थनिर्धारणमित्थं कृतं वर्तते पश्चाद्वा। नाम पाणिनिना न कृतश्चेत् अन्यैः कृतश्चेदपि अत्र दानम् इत्येतस्य अर्थः कः ग्राह्यः, प्रक्षेपः इति अर्थः इति कथयति। नन्वेवमपि कूटे घटं प्रक्षिपति, क्षन्तव्यः, कूपे घटं प्रक्षिपति जलं निष्कासयितुम्, एवं खलु। आहवनीये जलं प्रक्षिपति इत्यत्रापि जुहोति इति प्रयोगः स्यात् इत्यतः आह सचेति वैधे आधारे हविषश्च इति स्वभावात् लभ्यते। नाम सः प्रक्षेपः विधिबोधिते आधारे आहवनीयादौ पुरोडाशादिहविषः इति लभ्यते इत्यन्वयः। कुतः इत्यतः स्वभावादिति अनादिसिद्धलोकव्यवहारादित्यर्थः। स्वभावान् नाम अनादिसिद्धलोकव्यवहारात् एवं भवति। वैधे नाम विधेः अयं वैधः कः आधारः, स च वैधे आधारे हविषश्च इत्यपि उक्तं खलु। तदेव कथयन् अस्ति खलु, विधिबोधिते आधारे। विधिबोधितः वैधः, सः कः आधारः खलु। आहवनीयादौ पुरोडाशादिहविषः। विधिः नाम प्रायः वेदः इति अत्र गृहीतं स्यात्। वस्तु ब्रह्मणः नाम भवति विधिः इति, अथवा विधानं प्रकारान्तरेण अपि वक्तुं शक्यते। अतः नाम किं कथयति व्याख्याता, अनादिसिद्धलोकव्यवहारादित्यर्थः। नाम लोके हविषः प्रसङ्गे एव, नाम यागादिप्रसङ्गे एव अस्य धातोः प्रयोगः भवति। अतः अत्रैव अस्य प्रयोगः भवति, नान्यत्र इति भावः कथयति। तथा च कथयति विधिबोधिते आधारे विधिबोधितस्य देवतायै त्यज्यमानस्य हविषः प्रक्षेपे हुधातुर्वर्तते इति फलितम्।
एतच्च पूर्वमीमांसायां तृतीये सर्वप्रधानं हविषस्तदर्थत्वात् इत्यधिकरणे अध्वरमीमांसाकुतूहलवृत्तौ प्रपञ्चितमस्माभिः। बालमनोरमाकारः तत्र तत्र यत्र यत्र मीमांसाप्रसङ्गः उपस्थितः भवति तत्र नूनम् एव अध्वरमीमांसा कुतूहलवृत्तिः या कृता वर्तते वासुदेवदीक्षितवर्येण तस्यापि नूनमेव तत्र सः नाम उपस्थितिं करोति अथवा परिचयं ददाति। उत्तममेव, एतेन अस्माकमपि ज्ञानवर्धनं भवति। अस्माकं व्याख्यात्रा एतेन मीमांसाशास्त्रमादायापि कार्यं कृतं वर्तते, पुनश्च व्याकरणे तु महत्कार्यं कृतमेव इति कश्चन निश्चयः जायते। समीचीनं। कथयति मूले कथयति इतश्चत्वारः परस्मैपदिनः एवं खलु। हु दानादनयोः इति धातोः आरभ्य चत्वारः धातवः परस्मैपदिनः वर्तन्ते इति। समीचीनं। सूत्रं पठ्यते जुहोत्यादिभ्यः श्लुः। मूले अपि अत्रापि जुहोत्यादिभ्यः इति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। श्लुः इति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र जुहोतिः आदिः, जुहोतिः नाम हु इति ष्टिपानिर्देशः अस्ति। जुहोतिः आदिः येषां ते जुहोत्यादयः, तेभ्यः जुहोत्यादिभ्यः सम्यक् इत्यस्ति। कथयति शप इति मूले उक्तं खलु। शपः श्लुः स्यात्। मूले अपः इति जातं वर्तते, तत्तु न, एवं खलु। तत्र षकारः कर्तव्यः। यदि भवतां पुस्तके शुद्धः अस्ति पाठः तर्हि तु क्लेशः एव नास्ति, एवं किल। शपः श्लुः स्यात्। कुतः शपः इत्यर्थः लभ्यते? कथयति अधिप्रभृतिभ्यः इत्यतस्तदनुवृत्तेरिति भावः। सम्यक्। कथयति हु आ इति स्थिते, एवं खलु। परन्तु तिप् प्रत्यये अपि भवेत् खलु, तिप् प्रत्ययोपि भवेत् खलु। हु आ इति स्थिते शपः श्लौ कृते हु ति इति स्थिते, एवं खलु। शपः श्लुः, श्लुः नाम अदर्शनं, लोपः, एवं खलु। अतः हु ति इति स्थितिः लभ्यते। सम्यक्। हु आ इति नाम नाम शप्, कर्तरिशप् इत्यनेन तस्य शपः श्लुः क्रियते। श्लुः नाम अदर्शनम् अथवा लोपः। हु ति इति स्थितिः लभ्यते। ततः अत्र सूत्रम् आरभ्यते अग्रिमां प्रक्रियां। यतोहि लक्ष्यं किमस्ति? जुहोति इति लक्ष्यम् अस्ति। सम्यक्। सूत्रमस्ति श्लौ इति, एवं किल। तर्हि तत्र श्लौ इति षाष्ठं सूत्रं भवति, द्वित्वप्रकरणस्थं भवति, दशमं च सूत्रं भवति प्रथमपादस्य। कथयति शेषं पूरयति धातोर्द्वे स्तः। मूले कथयति नाम श्लौ इत्यत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा उपतिष्ठते। श्लौ श्लु इति यदा परतः भवति तदा धातोः द्वे स्तः, नाम धातोः द्वित्वं भवति। कुतः एतावान् अर्थः लभ्यते? कथयति एकाचो द्वे प्रथमस्य इत्यतः लिटिधातुरनभ्यासस्य इत्यतश्च तदनुवृत्तेरिति भावः। द्वित्वे कृते अभ्यासकार्यमभिप्रेत्य आह जुहोति। सम्यक्। तर्हि हु ति, हु ति इत्यवस्थायां श्लुः परतः अस्ति, नाम लोपः परतः अस्ति खलु। सः न दृश्यते चेदपि अस्ति तु अस्ति। अतः प्रकृते धातोः द्वित्वं भवति। हु ति अभ्यासकार्यं, नाम तदेव
कुहोश्चुः पुनः अभ्यासे चर्चा झुहुति तदनन्तरम् अभ्यासे चर्चितेन चर्त्वे सति जुहुति सम्यक् ततः धातोः गुणः भवति सार्वधातुकार्धधातुकयोः इत्यनेन वा न वा अतः जुहोति इति रूपं सिद्धं भवति लट्लकारे प्रथमपुरुषस्य एकवचने द्विवचने जुहुतः वा न वा अत्र गुणः न भवति अन्यत् सर्वं पूर्ववत् कुतः नीति च इत्यनेन निषेधः सार्वधातुकमपि इति च वयं जानीमः सम्यक् अग्रे कथयति मूले अदभ्यस्तात् इति अत् नाम बहुवचने इदमुच्यमानम् अस्ति झि प्रत्यय तिप्तस् झि झि झकारस्य अत् इति आदेशः भवति अतः जुहु अत् इ जुहु अति सम्यक् मूले कथयति हुष्णुवो सार्वधातुके इति यण् सम्यक् कथयति उवङपवादः इत्यर्थः इको यणचि इति तु भवतु परन्तु तस्य तु उवङ् इति अपवादः भवति स च उवङ्केन प्राप्तः भवति अचिष्णुधातुर्वाङ् युर्यङ् उवङ् परन्तु उवङपि अत्र नापेक्षितः इति कृत्वा हुष्णुवो सार्वधातुके इत्यनेन सूत्रेण तदिदञ्च सूत्रं पूर्वम् अस्माभिः पठितं वर्तते अतः यण् भवति जुह् उकारस्य वकारः व अत् इ जुह्वति इति रूपं भवति अतः प्रकृते तदेव जुहोति जुहुतः जुह्वति इति इमानि रूपाणि भवन्ति सम्यक् अग्रे लिटः विशेषः उच्यमानः वर्तते अन्यानि रूपाणि तु अस्माभिः लटि सर्वाणि वक्तव्यानि मध्यमपुरुषे जुहोषि जुहुथः जुहुथा जुहोमि जुहुवः जुहुमः इति इमानि रूपाणि भवन्ति इदानीम् अग्रे लिटि कश्चन विशेषः उच्यमानः वर्तते सः पठनीयः तदर्थं सूत्रम् अग्रे वर्तते व्याख्याता इङ्गितं करोति भीह्रि मूले पश्यामश्चेत् भीह्रि भ्रुवां श्लुवच्च इति व्याख्याता कथयति भीह्रि आम् भीह्रि भृहु येषां द्वन्द्वात् पञ्चम्यर्थे षष्ठी कथं नाम भीह्रि भृहुवाम् इति षष्ठीविभक्ते बहुवचनान्तम् अस्ति खलु पदं श्लुवत् इति अव्ययं भवति च इति चापि अव्ययं भवति सम्यक् कथयति भीश्च ह्रीश्च भा च न अर्थात् अस्य विग्रहः ज्ञेयः अस्माभिः भीश्च ह्रीश्च भा च हुश्च भीह्रीभृहुवः तेषां भीह्रीभृहुवाम् इतरेतरयोगद्वन्द्वसमासः वर्तते श्लौ इव श्लुवत् वति प्रत्ययान्तता अत्र भवति च इति अव्ययं भवति सम्यक् व्याख्याता कथयति कास् प्रत्ययादाममन्त्रे लिटि इत्यतः आम् लिटि इत्यनुवर्तते तदाह एतेभ्य इति भ्री धातुः अस्ति अत्र ह्री अस्ति भृ अस्ति पुनः हु अस्ति हु धातुः यश्च अस्माभिः अधुनैव पठ्यमानः वर्तते कथयति एतेभ्यः लिट्यां वा स्यात् इति नाम लिटि परतः आम् नाम आम् इति प्रत्ययः भवति वा स्यात् विकल्पेन भवति इति भावः आमि श्लौ इव कार्यञ्च यथा श्लू परतः भवति तदा श्लौ इत्यनेन द्वित्वादिकं भवति खलु अतः अत्र आमि परतः श्लौ इव कार्यम् अपि भवति इति सम्यक् व्याख्याता कथयति श्लुवत् इति सप्तम्यन्तात् वतिः इति अभिप्रेत्य आह आमि श्लौ इव कार्यं चेति इति इत्यस्ति जुहवाम् इति नाम तत्र जुहवान् चकार इति प्रयोगः अस्ति खलु तद्विषये कथने अस्ति कथयति आमि श्लौ इव द्वित्वे गुणः इति भावः सम्यक् तर्हि कथं प्रक्रिया तदेव हू धातोः लिट् भवति तिप् भवति णल् तस्य अ इति आदेशः भवति
भी ह्री भ्रुवां श्लुवच् इत्यनेन आम् प्रत्ययः भवति, श्लुवद्भावोऽपि भवति, अतः श्लौ इत्यनेन द्वित्वं भवति वा न वा? हु आम् एवं खलु। कृञः अपि अनुप्रयोगः भवेत् खलु, आमन्तात् गृध्वस्तियोगे सम्पद्यकर्तृच्युः एवं खलु। गृह्वस्तियोगसम्पत्तिर्कृतिः इति न, परन्तु कृञ्जानुप्रयुज्यते लिट् इति क्षन्तव्यः। अस्तु, अतः कृ नाम हु आम् कृ लिट् क्रियः अनुप्रयोगे सति लिडादयः आगमिष्यन्ति। सम्यक्। ततः तदेव लिटः तिबादेशः तदेव जुह्वान् चकार इत्यादिकं सर्वं जानीमः एव खलु। नाम हु इति स्थितिः भवति। अतः प्रकृते जुः आम् कृ आ इत्यवस्थायां तदेव द्वित्वादिकं नाम आमि परतः श्लौ इत्यनेन द्वित्वादिकं धातोः अपि भवति, जुः आम् इति तु भवत्येव। ततश्च जुः आम् इत्यवस्थायां तत्र यः नाम हु इत्यत्र उकारः वर्तते तस्य ओकारः भवति, सार्वधातुकारः इत्यनेन गुणः भवति, जुहो आम्। तदनन्तरं तस्य ओकारस्य अवादेशः भवति, जुह् अव आम्, जुह वाम्। चकार इत्येतस्य च रूपसिद्धिं वयं जानीमः। सम्यक्। मकारस्य अनुस्वारः भवति, अनुस्वारस्य अत्र वापदान्तस्य इत्यनेन परसवर्णत्वं भवति, विकल्पेन रूपद्वयं भवति, जुह्वान् चकार जुह्वान् चकार इति एवं खलु। तर्हि नाम तदेव अन्यानि रूपाणि कथम्? हु इति धातुः तु परस्मैपदी, अतः क्रियधातोः अपि परस्मैपदविधानमेव अत्र भविष्यति। आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इति न विस्मर्तव्यं, तद् नूनमेव स्मर्तव्यं। सम्यक्। अतः जुह्वान् चकार जुह्वान् चक्रतुः जुह्वान् चक्रुः एवं खलु। जुह्वान् चकर्थ जुह्वान् चक्रथुः जुह्वान् चक्र, जुह्वान् चकार जुह्वान् चकर, जुह्वान् चकृव जुह्वान् चकृम इत्यादीनि रूपाणि क्रियः अनुप्रयोगे सति भविष्यन्ति। सम्यक्। ततः भुवः अनुप्रयोगे अपि रूपाणि भविष्यन्ति खलु। जुह्वां बभूव, जुह्वाम् इति एतावत्पर्यन्तं तु पूर्ववदेव अस्ति। बभूव इत्येतस्य इत्येतद् रूपाणि इति इमानि रूपाणि अपि वयं जानीमः एव। जुह्वां बभूव जुह्वां बभूवतुः, जुह्वां बभूवुः, जुह्वां बभूविथ, जुह्वां बभूवथुः, जुह्वां बभूव उत्तमपुरुषे, जुह्वां बभूव जुह्वां बभूविव जुह्वां बभूविम। असः अनुप्रयोगे जुह्वां बभूव क्षन्तव्यः, जुह्वामास जुह्वामासतुः जुह्वामासुः जुह्वामासिथ जुह्वामासथुः जुह्वामास जुह्वामास जुह्वामासिव जुह्वामासिम एवं खलु। जुह्वामासिम इति इमानि रूपाणि लिटि आमः पक्षे भविष्यन्ति। यतोहि आम् वा स्यादित्युक्तम् अस्ति खलु, अतः आम् विकल्पेन एव अत्र भवति, नित्यतया तु न भवति। सम्यक्। अतः जुहाव कथयति व्याख्याता, जुह्वथुः जुह्वतुः इति नाम तत्र किमपि नास्ति, अणलि परतः वृद्धिः भविष्यति। अतः जुहाव जुह्वतुः इति द्विवचने, बहुवचनस्य रूपं व्याख्यात्रा न प्रदत्तं, जुहुवुः इति रूपं भविष्यति। मध्यमपुरुषस्य एकवचने व्याख्यात्रा रूपं दत्तमस्ति, जुहविथ। समीचीनं। पक्षे जुहोथ नाम विकल्पेन इट् अत्र भविष्यति इति रूपद्वयं। द्विवचने जुहवथुः, बहुवचने च जुहुव, उत्तमपुरुषे जुहाव जुहव, णोत्तमो वा इति स्मर्तव्यं। ततः जुहुविव जुहुविम इति इमानि रूपाणि अत्र भविष्यन्ति। ततः
तत्र लुटः रूपम् अग्रे उच्यमानं वर्तते। होता, होतारौ, होतारः, हो कथमन्यानि रूपाणि? होतासि, होतास्थः, होतास्थ, होतास्मि, होतास्वः, होतास्मः। लृटः अपि रूपं मूले प्रदत्तमस्ति, होष्यति, होष्यति, होष्यतः, होष्यन्ति, अपि च सकर्मकः एषः धातुः वर्तते। होष्यसि, होष्यथः, होष्यथ, होष्यामि, होष्यावः, होष्यामः। ततः लोटि प्रथमपुरुषस्य एकवचने जुहोति आसीत् खलु, जुहोतु अत्र भविष्यति। तातङ्गः पक्षे जुहुतात्, द्विवचने जुहुतां, बहुवचने जुह्वतु। मध्यमपुरुषे कश्चन विशेषः अत्र उच्यमानः वर्तते। कथयति हेर्धिरिति। मूले हेर्धिः, जुहुधिः, नाम हुझल्भ्यो हेर्धिः, तत्र हु इति पठितं खलु, अतः तत् स्मारयन् अस्ति। हु इति धातुः पठितः खलु सूत्रे, अतः कथयति इत्यनेन इति भावः। अतः जुहुधि, ततश्च पक्षे तातङ्गः पक्षे जुहुतात्, द्विवचने जुहुतं, बहुवचने जुहुता, उत्तमपुरुषस्य एकवचने जुहवानि, आडुत्तमस्य पिच् इत्यादिकमपि स्मर्तव्यं। जुहुवाव, जुहवाव, जुहवाम इति इमानि च रूपाणि अवगन्तव्यानि। व्याख्याता कथयति जुहवानि इत्यत्र आटः पित्वेन अङित्वात् गुणे प्राप्ते तं बाधित्वा हुष्णवोस्सार्वधातुके इति यणि प्राप्ते आह, आटि परे, कश्चन विशेषः उत्तमपुरुषे उच्यमानः वर्तते। आटि परत्वात् गुणः, आटि परत्वात् इति हुष्णवोस्सार्वधातुके इत्यपेक्षया गुणः परत्वादित्यर्थः। एवं खलु, जुहवानि इति इमानि रूपाणि लोटस्थानि, नाम लोट् लकारे भवन्ति इति भावः। ततः अग्रे लकारः भवति लङ् लकारः। अग्रे कथयति व्याख्याता लङि आह, लङि अजुहोत्, अजुहुताम् इति सिद्धवत् कृत्य सिजभ्यस्तविधिभ्यश्च इति जुसि हुष्णवो सार्वधातुके इति यणमाशङ्क्य आह परत्वाज्जुसि चेति गुणः इति। मूले उक्तं खलु, परत्वाज्जुसि च इति गुणः बहुवचने। एकवचने किम्? अजुहोत्, द्विवचने अजुहुतां, बहुवचने अजुहवुः इति रूपाणि भवन्ति। सम्यक् व्याख्याता कथयति अजुहूरिति। अग्रे कथयति अजुहोः, अजुहुतम्, अजुहुता, अजुहवम्, अजुहुवा, अजुहुम इति लङः सर्वाणि रूपाणि उक्तवान्। ततः अग्रे तु मूले तत्र विधिलिङ्गलकारस्य रूपम् एकं प्रदत्तं दृश्यते। जुहुयात्, जुहुयात्, जुहुयातां, जुहुयुः, जुहुयाः, जुहुयातं, जुहुयात, जुहुयाम, जुहुयाव, जुहुयां, जुहुयाव, जुहुयाम। आशीलिङ्गलकारस्य रूपम् अग्रे कथयन् अस्ति। मूले एकं रूपं ददाति हूयात्। कथमन्यानि रूपाणि? अकृत्सार्वधातुकयोर् दीर्घः इत्यादिकं स्मर्तव्यं। हूयात्, हूयास्तां, हूयासुः, हूयाः, हूयास्तं, हूयास्त, हूयासं, हूयास्व, हूयास्म। सम्यक्। ततः अग्रे लुङः विषये उच्यमानं वर्तते। अहौषीदिति मूले अपि उक्तम्। अहूषीत् कथं रूपाणि? व्याख्याता कथयति सिचिवृद्धिः, अहौष्टाम् इत्यादि। अहूषीत्, अहौष्टाम्, अहौषुः, अहौषीः, अहौष्टम्, अहौष्ट, अहौषम्, अहौष्व, अहौष्म इति इमानि रूपाणि भवन्ति। लृङः रूपं कथयति अहोष्यत्। कथमन्यानि रूपाणि? अहोष्यत्, अहोष्यताम्, अहोष्यन्, अहोष्यः, अहोष्यतम्, अहोष्यत, अहोष्यम्, अहोष्याव, अहोष्याम इति इमानि रूपाणि भवन्ति। अग्रे एतद्धातुगतः एतावानेव अत्र विशेषः भवति। अग्रे धातुः अस्ति ङिभि भय इति। एवं खलु, कथयति अनिट् ईदन्तः, ईकारान्तः एषः धातुः भवति। ईदित् अस्ति इति कदाचित् भ्रमः न भवेत् इति स्पष्टतार्थं कथयन् अस्ति। समीचीनम्। ङिभि भये कथयति शपः श्लौ द्वित्वादिमत्वा आह बिभेति इति। एवं खलु, अभ्यासस्य ह्रस्वः भविष्यति। एवं खलु, भी तिप्, भी शप् तिप्। एवं खलु, श्लुः, श्लौ द्वित्वं, भीभीति, भीभीति,
ततः अभ्यासहरस्वः तत्र अभ्यासे चर्च इत्यपि अभ्यासहरस्वः इति च भीति गुणः बिभेति सम्यक्। ततः प्रथमपुरुषस्य एकवचने बिभेति इति रूपं सिद्धम्। अग्रे कश्चन विशेषः अस्ति। षष्ठं सूत्रं पठ्यते अग्रे भियोऽन्यतरस्याम् इति। तत्र भियः इति षष्ठ्यन्तं पदं भवति, अन्यतरस्याम् इति सप्तम्यन्तं पदं भवति। आहत्य तत्र द्वे पदे अस्मिन् सूत्रे स्तः। व्याख्याता कथयति इद्दरिद्रस्य इत्यतः इत् इति, गमहनजन इत्यतः ङितीति, ईहल्यघोः इत्यतः हलि इति, अतुत्सार्वधातुके इत्यतः सार्वधातुके इति च अनुवर्तते इति अभिप्रेत्य शेषं पूरयति। इकारः स्यात् इत्यादिना नाम सूत्रार्थं पश्यति, सूत्रार्थं कथयति शेषपूरणेन। इकारः नाम भियः इति योजनीयम्। भियः इकारः स्यात् हलादौ क्ङिति सार्वधातुके, हलादिः क्ङित् सार्वधातुकप्रत्ययः यदा परतः भवति तदा इकारः विकल्पेन भवति। सम्यक्। गुणस्तु न भवति यतोहि क्ङित् परत्वं भवति, परन्तु ईकारः यः अस्ति तस्य विकल्पेन इकारादेशः भवति। नाम एकत्र ह्रस्वः इकारः भवति, अपरत्र दीर्घः ईकारः भवति इति भावः। अतः रूपद्वयं लभ्यते। किं तद् बिभीतः बिभीतः बिभीतः। सम्यक्। बहुवचने तु बिभ्यति इति प्रयोगं कथयति। कः विशेषः? अदभ्यस्तात् इत्यतु नाम एतेन झस्य अत् भवति इति भावः। सम्यक्। मध्यमपुरुषे कथं रूपाणि भवेयुः तर्हि? बिभेषि, बिभिथः, बिभीथः। बिभिथ नाम विकल्पेन नाम इत्वं, बहुवचने बिभिथ बिभीथ, उत्तमपुरुषे बिभेमि, बिभिवः बिभीवः, बिभिमः बिभीमः इति इमानि रूपाणि भवन्ति। सम्यक्। ततः लटः क्रमः अस्ति अग्रे। आं भविष्यति। किं स्मर्तव्यं? भीह्री भ्रुवां श्लुवच्च। व्याख्याता कथयति बिभयाम् इति मूले उक्तं खलु, बिभयां चकार। सम्यक्। कथयति भीह्री भ्रुवां श्लुवच्च इति श्लुवत्वात् द्वित्वादीति भावः। सम्यक्। यतः पूर्वं जुह्वां चकार इत्यादिषु विशेषः दृष्टः, तद्वत् अत्रापि रूपं भवति बिभयां चकार। तर्हि बिभयां चकार, बिभयां चक्रतुः, बिभयां चक्रुः, बिभयां चकर्थ, बिभयां चक्रथुः, बिभयां चक्र, बिभयां चकार, बिभयां चकर, बिभयां चक्रुव, बिभयां चक्रुम। समीचीनम्। भुवः अनुप्रयोगे बिभयां बभूव, बिभयां बभूवतुः, बिभयां बभूवुः, बिभयां बभूविथ, बिभयां बभूवथुः, बिभयां बभूव, बिभयां बभूव, बिभयां बभूविव, बिभयां बभूविम। असः अनुप्रयोगे बिभयामास, बिभयामासतुः, बिभयामासुः, बिभयामासिथ, बिभयामासथुः, बिभयामास, बिभयामास, बिभयामासिव, बिभयामासिम इति इमानि रूपाणि भवन्ति। बिभाय नाम आम् यस्मिन् पक्षेन भवति तत्र तदेव अचुन्यणिति वृद्धौ सत्याम् आयादेशे च सति इमानि रूपाणि भवन्ति। अतः तत्र बिभाय बिभयामास, क्षन्तव्य, बिभाय बिभ्यतुः बिभ्युः, एवं खलु। बिभाय बिभ्यतुः बिभ्युः, बिभयिथ बिभेथ इति रूपद्वयं, बिभ्यथुः बिभ्य, बिभाय बिभय अणुलुत्तमो वा उत्तमपुरुषे, एवं खलु। बिभ्यीव बिभ्यीम इति इमानि रूपाणि लिटि
पक्षे भवन्ति। यस्मिन् पक्षे आं न भवति तस्मिन् पक्षे इति भावः। समीचीनम्। अग्रिमः लकारः भवति लोट् लकारः। तस्य रूपम् एकमेव मूले प्रदत्तमस्ति, भेता। कथं रूपाणि? भेता, भेतारौ, भेतारः, भेतासि, भेतास्थः, भेतास्थ, भेतास्मि, भेतास्वः, भेतास्मः। लृटि भेष्यति, व्याख्यायां नास्ति, मूलेपि नास्ति, परन्तु अस्माभिः स्वयं प्रक्रियाम् अवगत्य रूपाणि वक्तव्यानि। भेष्यति, भेष्यतः, भेष्यन्ति, भेष्यसि, भेष्यथः, भेष्यथः, भेष्यामि, भेष्यावः, भेष्यामः। ततः लोट् लकारस्य रूपं प्रदत्तं अस्ति, बिभ्यतु। बिभ्यतु इति बहुवचनस्य रूपम् अस्ति, व्याख्यात्रा यद्दत्तं वर्तते। अतः कथं रूपाणि? बिभेतु, बिभितात्, बिभीतात्, भियोन्यतरस्यां हलादौ क्ङिति इति उच्यते खलु। अतः तातङि सति विकल्पेन रूपद्वयं, नाम इत्त्वं विकल्पेन भविष्यति। अतः बिभेतु, बिभितात्, बिभीतात् द्विवचने बिभितां, बिभीतां, बहुवचने बिभ्यतु, बहुवचनस्य रूपं व्याख्यात्र उच्यमानम् अस्ति। एवं खलु? बिभ्यतु, नैव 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 क्षन्तव्यः। व्याख्यातादौ व्याख्यात्र लिटः रूपम् उक्तम् अस्ति। सम्यक् सम्यक्। बिभ्यतु इति। ततः बिभीत, बिभेव, बिभेथ, बिभ्यिव, बिभ्यिम, तानि उक्तानि एव अस्माभिः। अग्रे अस्ति भेतेति, नाम लुटः अपि रूपाणि अस्माभिः उक्तानि सन्ति। भेष्यति इति लृटः अपि उक्तानि सन्ति। ततः लोटः रूपाणि अग्रे सन्ति। किं? बिभेतु, बिभेतु, बिभितात्, बिभितात्, बिभितां, बिभीतां, बिभ्यतु इति प्रथमपुरुषः लोटः। मध्यमपुरुषः बिभिः, बिभीः, बिभितात्, बिभीतात् इति चत्वारि रूपाणि एकवचने। द्विवचने बिभितं, बिभीतम् इति रूपद्वयं, बहुवचने पुनः रूपद्वयं, बिभिता, बिभीता। सम्यक्। उत्तमपुरुषे कथयति बिभयानि, बिभयाव, बिभयामः। सम्यक्। तदनन्तरं लङ्लकारः अग्रे वर्तते। तत्र कथयति अबिभेत्, अबिभितां, मध्यम द्विवचने, प्रथमपुरुषस्य द्विवचने रूपद्वयम्, अबिभिताम्, अबिभीतां, तदेव भियोन्यतरस्याम् इति पुरस्कृत्य। अबिभयुः, अबिभयुः इति बहुवचने। मध्यमपुरुषे अबिभेः इत्येकं रूपं, द्विवचने अबिभितम्, अबिभीतम् इति रूपद्वयं, बहुवचने अपि इत्त्वविकल्पेन अबिभिता, अबिभीता इति रूपद्वयम्। उत्तमपुरुषे अबिभयम् इति एकं रूपम् एकवचने, द्विवचने अबिभिव, अबिभीव इति रूपद्वयं, बहुवचने अबिभिम, अबिभीम इति रूपद्वयं च भवति। सम्यक्। ततः विधिलिङ्गलकारे अपि रूपद्वयं कथयन्नस्ति, बिभियात्, बिभीयात् इति। सम्यक्। बिभियात्, बिभीयात् द्विवचने, बिभीयातां, बिभीयातां, बहुवचने बिभियुः, बिभीयुः, सर्वत्र इत्त्वविकल्पः। मध्यमपुरुषे बिभियाः, बिभीयाः, बिभीयातं, बिभीयातं, बिभीयात, बिभीयात। उत्तमपुरुषे बिभियां, बिभीयाव, बिभीयाव, बिभियाम, बिभीयाम, बिभियात् इत्यादि इति कथयति व्याख्याः। अग्रे कथयति आशीर्लिङ्गि भियात्, भियास्तां। कथं रूपाणि? भियात्, भियास्तां, भियासुः, भियाः, भियास्तं, भियास्त, भियासं, भियास्व, भियास्म। लुङः रूपं कथयति व्याख्याः। अग्रे अभैषीत्। कथं तर्हि रूपाणि? अभैषीत्, अभैष्टाम्, अभैषुः, अभैषीः, अभैष्टम्, अभैष्ट, अभैषम्, अभैष्व, अभैष्म। ततः लृङः रूपमग्रे कथयति अभेष्यत्, अभेष्यताम्, अभेष्यन्, अभेष्यः, अभेष्यतम्, अभेष्यत, अभेष्यम्, अभेष्याव, अभेष्याम। अकर्मकः एवं धातुः। अस्य सर्वाणि अपि रूपाणि अस्माभिः उक्तानि, तत्र तत्र विशेषोऽपि दृष्टः। सम्यक्। इदानीं भीह्री भ्रूवांशुवच्च इति सूत्रे ह्री इति धातुः अपि अस्ति खलु, सः अग्रे पठ्यमानः वर्तते। भी पठितः तत्रत्यः, हू पठितः, ह्री अधुना पठ्यमानः वर्तते। ह्रीलज्जायाम् इति कथयति व्याख्याता। कथयति च अनिट् अयं धातुः
अनिट् वर्तते। सम्यक्। तत्र जिह्रेति नाम भीति धातोः यथा रूपाणि खलु तद्वदत्रापि एवं खलु। जिह्रेति जिह्रीतः जिह्रियति बहुवचने किं जिह्रियति व्याख्याता कथयति अदभ्यस्तात् इति अत् क्षन्तव्यः। इदानीम् अदादेशः भवति इयङ् अचिष्णुधातुः युर्यम् इत्यनेन इयङ् आदेशश्च भवति जिह्रियति इति च रूपं तत्र सिद्धं भवति। सम्यक्। ततः जिह्रयाञ्चकार जिह्रयाम् इति व्याख्याता कथयति भीह्रीभ्रुवां श्लुवच्च इत्यां तेन आं भवति श्लुवत्वात् द्वित्वादीति भावः। अतः कथं रूपाणि तदेव जिह्रयाञ्चकार जिह्रयाञ्चक्रतुः जिह्रयाञ्चक्रुः जिह्रयाञ्चकर्थ जिह्रयाञ्चक्रतुः चक्रतुः जिह्रयाञ्चक्र जिह्रयाञ्चकार जिह्रयाञ्चकर जिह्रयाञ्चक्रतुः क्षन्तव्यः जिह्रयाञ्चक्रुव जिह्रयाञ्चक्रिम भुवः अनुप्रयोगः जिह्रयां बभूव जिह्रयां बभूवतुः जिह्रयां बभूवुः जिह्रयां बभूविथ जिह्रयां बभूवथुः जिह्रयां बभूव जिह्रयां बभूव जिह्रयां बभूविव जिह्रयां बभूविम। समीचीनम्। अग्रे आम् यस्मिन् पक्षे न भवति तस्मिन् पक्षे जिह्राय इत्यादीनि रूपाणि तत्र व्याख्याता कथयति जिह्राय प्रथमपुरुषस्य सर्वाणि न उक्तवान् सः रूपाणि जिह्राय तत्र जिह्राय इति एकं रूपं खलु पुनश्च द्विवचने नाम तत्र जिह्राय जिह्रयतुः एवं खलु जिह्रयतुः जिह्रयुः ह्री इति अस्ति खलु तर्हि जिह्राय जिह्र्यतुः जिह्र्युः इति स्यात् बहुवचने एवं खलु। मध्यमपुरुषे जिह्रयिथ इति कथयन् अस्ति जिह्रयिथ जिह्रेथ इति रूपद्वयं। सम्यक्। द्विवचने जिह्र्यथुः जिह्र्य इति बहुवचने उत्तमपुरुषस्य एकवचने जिह्राय जिह्रय अणुत्तमो वा द्विवचनस्य रूपं व्याख्याता कथयन् अस्ति जिह्रयिव बहुवचने जिह्रयिम इति इमानि च रूपाणि भवेयुः। समीचीनम्। इति लिट् लकारः। ततः तत्र लुटः रूपमेकं व्याख्यात्रा प्रदत्तं वर्तते ह्रेता इति। ह्रेता ह्रेतारौ ह्रेतारः ह्रेतासि ह्रेतास्थः ह्रेतास्थ ह्रेतास्मि ह्रेतास्वः ह्रेतास्मः लृटः रूपं दत्तं ह्रेष्यति ह्रेष्यतः ह्रेष्यन्ति ह्रेष्यसि ह्रेष्यथः ह्रेष्यथः ह्रेष्यामि ह्रेष्यावः ह्रेष्यामः। ततः लोटः कानिचन रूपाणि दत्तानि जिह्रेतु जिह्रीतात् द्विवचने जिह्रीतां बहुवचने जिह्रियतु मध्यमपुरुषस्य एकवचनस्य रूपं व्याख्यात्रा प्रदत्तं जिह्रीः। सम्यक्। द्विवचने नाम पक्षे तातङ्गः पक्षे जिह्रीतात् द्विवचने जिह्रीतं बहुवचने जिह्रीत उत्तमपुरुषस्य तत्र जिह्रयाणि इति एकं रूपं दत्तं द्विवचने जिह्रयाव जिह्रयाम इति इमानि रूपाणि भवन्ति। लङः रूपमेकं प्रदत्तं व्याख्यात्रा अजिह्रेत् कथं रूपाणि अजिह्रेत् अजिह्रीताम् अजिह्रयुः अजिह्रेः अजिह्रीतम् अजिह्रीत अजिह्रयम् अजिह्रीव अजिह्रीम इति उत्तमपुरुषे च रूपाणि भवन्ति। समीचीनम्। ततः जिह्रीयात् इति विधिङ्लकारस्यापि एकं रूपं दृश्यते जिह्रीयात् जिह्रीयातां जिह्रीयुः जिह्रीयाः जिह्रीयातं जिह्रीयात जिह्रीयां जिह्रीयाव जिह्रीयाम इति इमानि रूपाणि भवन्ति। आशीर्लिङ्गः अपि एकं रूपं दत्तं ह्रीयात् अन्यानि च कथं ह्रीयास्तां ह्रीयासुः ह्रीयाः ह्रीयास्तं ह्रीयास्त ह्रीयासं ह्रीयास्व ह्रीयास्म
इमानि रूपाणि भवन्ति। ततः लुङः एकं रूपं दत्तम् अह्रैषीत्, अह्रैष्टाम्, अह्रैषुः, अह्रैषीः, अह्रैष्टम्, अह्रैष्ट, अह्रैषम्, अह्रैष्व, अह्रैष्म। ततः लुङ्लकारे अह्रेष्यत् इति भवति। अह्रेष्यत्, अह्रेष्यताम्, अह्रेष्यन्, अह्रेष्यः, अह्रेष्यतम्, अह्रेष्यत, अह्रेष्यम्, अह्रेष्याव, अह्रेष्याम इति इमानि च रूपाणि तत्र भवन्ति। सम्यक्। ह्रीधातोः विशेषः दृष्टः। इदानीम् अग्रिमं धातुं पश्यामः। व्याख्याता कथयति प्रूधातुः सेट् मूले उक्तं प्रूः पालनपूरणयोः इत्यस्ति। पालनार्थे पूरणार्थे च अयं धातुः भवति। सकर्मकः अयं धातुः। समीचीनं। प्रूधातुः सेट् लटस्तिपिशपिश्लौ द्वित्वे प्रू प्रू इति स्थिते। प्रू प्रू तिप् तिप् अपि स्वीकर्तव्यः इति स्थिते सूत्रम् आरभ्यते। किम्? अर्तिविपर्त्योश्च इत्यस्ति। अर्तिविपर्त्योः इति षष्ठीविभक्तेः द्विवचनान्तं रूपं भवति। च इति अव्ययपदं भवति। सम्यक्। अत्र लोपोऽभ्यासस्य व्याख्याता कथयति इत्यस्मात् अभ्यासस्य इति भ्रियाम्यत् इत्यस्मात् इदिति निजान्त्रयाणां गुणश्लौ एवम् अस्ति खलु सूत्रम्। इत्यतः श्लौ इति च अनुवर्तते इति अभिप्रेत्य शेषं पूरयति अभ्यासस्येत्यादिना। सम्यक्। अर्ति इत्यनेन ऋ धातुः ऋगतौ इति धातुः विवक्षितः। पृ धातुस्तु अस्माभिः पठ्यमानः एव अस्ति। तस्यापि स्थितिनिर्देशः कृतः अस्ति पिपर्ति इति उक्त्वा। समीचीनं। मूले सूत्रार्थः द्रष्टव्यः। अभ्यासस्य नाम अर्ति अपि च पिपर्ति नाम ऋ अपि च पृ इत्यनयोः अभ्यासस्य इकारः अन्तादेशः स्यात् श्लौ। सम्यक्। वयं जानीमः पूर्वोऽभ्यासः भवति। पूर्वः अभ्यासः द्वित्वानन्तरं पूर्वः यः भवति तस्य अभ्याससंज्ञा भवति। सम्यक्। अभ्यासस्य इकारः अन्तादेशः स्यात् श्लौ परतः उच्यते। तथा च व्याख्यात्र उच्यते तथा च अभ्यासे ऋकारस्य इत्वे रपरत्वे नाम प्रूप्रूति इति आसीत् खलु। तर्हि अभ्यासस्य ऋकारे इत्वे रपरत्वे ऋकारस्य इत्वे रपरत्वे इर् भवति खलु। पिर्पृ ति इति भवति हलादिशेषे। पिपृ ति उत्तरखण्डस्य गुणे रपरत्वे पिपर्तीति वक्ष्यति। सम्यक्। तत्र उत्तरखण्डऋकारस्य उत्तम शङ्कितुम् आह नाम शङ्काव्याजेन सूत्रं बोधयन् अस्ति ग्रन्थकारः। अस्य शैली भवति सा वयं जानीमः। उदोष्ठ्य व्याख्याता इङ्गितं करोति। उदोष्ठ्य मूले अस्ति उदोष्ठ्यपूर्वस्य। शङ्काव्याजेन सूत्रं बोध्यते परन्तु अग्रे यत्रस्य प्रयोजनं भविष्यति तत्र अस्माकं सुलभता काचित् नाम सौकर्यं किञ्चन भविष्यति अस्य सूत्रस्य तत्र प्रवृत्तिं कर्तुं। सम्यक्। तर्हि उदोष्ठ्यपूर्वस्य तत्र उदोष्ठ्यपूर्वस्य इति सूत्रे पदद्वयम् उत् इति प्रथमं पदं प्रथमान्तं भवति। ओष्ठ्यपूर्वस्य इति षष्ठ्यन्तं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। तत्र ओष्ठ्यः पूर्वः यस्य सः ओष्ठ्यपूर्वः तस्य ओष्ठ्यपूर्वस्य। अपि च किन्नाम ओष्ठ्यम् ओष्ठयोः भवम् ओष्ठ्यम् एवं खलु। एवं विग्रहः अत्र कर्तुं शक्यते। व्याख्याता कथयति ऋत धातोः इत्यतः ऋत इत्यनुवर्तते अङ्गस्य इत्यधिकृतम् इहापि अनुवृत्तम् आवर्तते। एकम् अवयवषष्ठ्यन्तम् ओष्ठ्यस्य विशेषणम् अपरं तु हृदा विशेष्यते तदन्तविधिः। तदा अङ्गावयवौष्ठ्येत्यादिना सूत्रार्थः मूले द्रष्टव्यः। अङ्गावयव औष्ठ्यपूर्वः यः ऋत् तदन्तस्य अङ्गस्य उत् स्यात् इति।
एवं खलु। अङ्गस्य अवयवभूतः ओष्ठस्थानी वर्णः कश्चन यदि पूर्वं भवति, सः कः नाम तादृशः यः ऋवर्णः ऋवर्णः तदन्तस्य अङ्गस्य उदादेशः भवति। उदादेशः नाम तप्रकरणमस्ति, उकारादेशः भवति इति भावः। अङ्गावयव औष्ठ्यपूर्वः यः ऋत् नाम सः ऋत् औष्ठ्यपूर्वः स्यात्, औष्ठ्यं पूर्वं यस्मात् तदन्तस्य अङ्गस्य ऋत्यत्र तथैव अस्ति खलु। औष्ठ्यं पकारः पूर्वम् अस्ति एव खलु। एवं खलु। तर्हि अस्माकं का स्थितिः अस्ति? पिपर्ति इति वक्ष्यति। तत्र उत्तरखण्डे पूर्वं पश्यन्तु बालमनोरमा, तत्र उत्तरखण्डे ऋकारस्य उत्वं शङ्कितमाह। पि पृ ति इत्यवस्थायां यत्र ऋकारः अस्ति, सद्यः गुणः न कृतः अस्ति, तत्र यः ऋ वर्णः वर्तते सः औष्ठ्यपूर्वः नाम पकारपूर्वः अस्ति एव। पकारस्य उच्चारणस्थानम् औष्ठ्यं भवत्येव, अतः तस्य ऋकारस्य उत्वं शङ्कितुम् अत्र इदम् उक्तं वर्तते। तर्हि उत्वं प्राप्तं, तस्य वारणं तु वक्ष्यते, परन्तु तत्र अग्रे कथयन्नस्ति किम् नाम व्याख्याता किञ्चित् प्रत्युदाहरणानि प्रदाय उदोष्ठ्यपूर्वस्य इति सूत्रं सम्यक्तया बोधयन्नस्ति। कथयति अङ्गावयवेति किं समीरणः ऋगतौ क्रयादिः तस्मात् नाम समीरणः इत्येतस्मिन् विषये कथयति। अङ्गावयवः इति नोच्येत यदि तर्हि का हानिः इति उच्यमानमस्ति। ऋगतौ क्रयादिः तस्मात् सम्पूर्वात् तप्रत्यये शुकः कितिति इणनिषेधे ऋत् इद्धातोः इति इत्वे रपरत्वे हलिच इति दीर्घे रदाभ्यां निष्ठातो पूर्वस्य रदः इति निष्ठानत्वे तस्य णत्वे तस्य अर्थात् तकारस्य णत्वे समीरण इति रूपम्। एवं खलु सम्यक् रूपसिद्धिः अवगन्तव्या। ततः अत्रत्यः सिद्धान्तः अथवा इदं प्रत्युदाहरणं यद् व्याख्यात्र आरब्धमस्ति तद् अवगन्तुं शक्यं। कथयति तत्र मकारात्मक औष्ठ्यपूर्वत्वात् इत्थं बाधित्वा उत्तम स्यात्। एवं खलु समीरणः इति न स्यात्, समूर्णः इति किमपि अनिष्टं स्यात्। अङ्गावयव इत्युक्तौ तु मकारस्य ओष्ठस्य अङ्गावयवत्वाभावात् उत्पन्नं भवति। तथा च प्रकृते नाम प्रकृतमागच्छति अधुना प्रूति प्रूति पि इत्यपि स्वीकर्तुमिति चिन्तयामि। इत्यत्र इदमुत्वं स्यादिति शङ्का प्राप्ता, तां परिहरति गुणवृद्धिः इति इममिति मूले पश्यन्तु। गुणवृद्धिपरत्वात् इमं बाधेते। गुणः वा वृद्धिर्वा यथा यथम् इमं कम् उत्वं तदेव व्याख्याता कथयति। इममिति उत्वविधिम् इत्यर्थः परत्वात्। यतोहि इदं पूर्वमस्ति, सार्वधातुकार्धधातुके इति गुणविधानं च परतः वर्तते, अतः तद् एतम् उतम् अथवा उदादेशम् एतं प्रबाध्य प्रवर्तते इति भावः। समीचीनम्। अग्रे कथयति उत्वात् परत्वात् गुण इति भावः। सम्यक्। ततः पिपृतस् इति स्थिते आह उत्वमिति। पिपृतस् इति स्थिते कथयति उत्वं रपरत्वं कस्मिन् पिपर्ति इति सिद्धं खलु। द्विवचने कथयति। यतोहि पिपर्ति इति तु एकवचने सिद्धं, द्विवचने तु पिपूर्तः, अत्र तस्य प्रयोजनमस्ति। अतः एकवचने तु शङ्काव्याजनसूत्रं बोधितम्, आवश्यकता तत्र तस्य सद्यः एव अस्माभिः दृश्यमाना अस्ति द्विवचने। तर्हि पिपृतस् इति स्थिते आह उत्वमिति कथयति। ङित्वेन गुणाभावेन उदोष्ठ्यपूर्वसित्युत्तमिति उत्वमिति भावः। पिपुरतीति इति बहुवचने अस्ति। कथयति अभ्यस्तत्वात् अदादेशः ङित्वात्
गुणाभत्वात् ङित्वात् गुणाभावात् इति वा वक्तव्यमिति चिन्तयामि। ङित्वात् गुणाभावात् अभत्वात् न तथा न युज्यते खलु, गुणाभावात् इति वा वक्तव्यम् इति चिन्तयामः। अस्तु, गुणाभावात् उत्तमिति भावः। अस्तु, तर्हि पिपुरति इति बहुवचनस्य इदं रूपं भवति। मध्यमपुरुषे व्याख्याता कथयति पिपर्षि, पिपूर्थः, पिपूर्थः, पिपर्मि, पिपूर्वः, पिपूर्मः इति इमानि विशिष्टानि प्रूधातोः रूपाणि सन्ति। लटिणल्याः पपारेति, एवं खलु उक्तं खलु, पपार कथयति उत्वात् परत्वात् वृद्धिर्भावः अतुण्यनित्यनेन। अर्तिविपर्त्योश्च इति अभ्यासस्य नेत्वं तत्र श्लौ इत्यनुवृत्तेः। अत्र तु श्लोः प्रसङ्गे एव नास्ति, सार्धधातुलकारे एव तस्य प्रसङ्गः, यतोहि शपः अपवादः सः। एवं खलु, किमुक्तं प्राप्त इति, नाम तत्र कोक्तं लिटि ऋच्छत्रुतां सूत्रं पूर्वं पठितमस्ति इति गुणे प्राप्ते, नाम क्व तत्र पपार इति साधितम् अर्तिपिपर्त्योषिते अभ्यासस्य नेतम्। अस्तु, प्राप्त इति गुणे कथयति प्राप्ते इति मूले उक्तं खलु। कितिलिटि नाम द्विवचने कितिलिट् परतः लभ्यते खलु। कितिलिटि ऋच्छत्रुताम् इति गुणे प्राप्ते, गुणे नित्यं प्राप्ते इत्यर्थः, नाम नित्यतया गुणे प्राप्ते। तत्र सूत्रमारभ्यते, सूत्रं च वर्तते एवं। कथं व्याख्याता इङ्गितं करोति, शूद्रूप्रां मूले पश्यामश्चेत् शूद्रूप्रां ह्रस्वो वा इति। सम्यक्। तर्हि तत्र नाम वस्तुतः पपार इति साधितं खलु, द्विवचने पप्रतुः पपरतुः इति रूपद्वयं साधनीयं वर्तते। तत्र गुणे नित्यं प्राप्ते, नित्यतया गुणः नापेक्षितः, अतः इदं सूत्रमारब्धं, शूद्रूप्रां ह्रस्वो वा। साप्तमिकमिदं सूत्रं वर्तते। व्याख्याता कथयति शूद्रूपृ येषां द्वन्द्वः। सूत्रे शूद्रूप्राम् इति प्रथमं पदं षष्ठ्यन्तं, षष्ठीबहुवचनान्तं, ह्रस्वः इति प्रथमान्तं, वा इति अव्ययं च अस्ति। शूद्रूपृ येषां द्वन्द्वः इति व्याख्यातरा उच्यमानमस्ति। शू च द्रू च प्रू च, शूद्रूप्रः तेषां शूद्रूप्रां, ह्रस्वः इति प्रथमान्तं, वा इति अव्ययम्। लिटि इति मूले उक्तं खलु, येषां कितिलिटि ह्रस्वो वा स्यात्। कथयति दयतेर्दिगिलिटि इत्यतस्तदनुवृत्तेरिति भावः, एवं खलु। यद्यपि पूर्वसूत्रेषु क्वापि कितीति न दृष्टं, तथापि अस्य ऋच्छत्रुतामिति गुणापवादत्वात् गुणस्य च तस्य किदर्थत्वात् कितीत्युक्तं, युक्त्या कितीति अर्थः लभ्यते इति भावः। सम्यक्। तर्हि विकल्पेन ह्रस्वः भवेत् इत्युक्तं। समीचीनं। तर्हि कथयति पप्रुर् अतुस्, पक्षे गुणः इत्यपि उक्तं खलु। पप्रतु तत्र अस्माभिः पप्रतुः पप्रुः, पपरतुः पपरु इत्यादीनि रूपाणि साधनीयानि खलु। अतः कथयति पप्रुर् अतुस्। अस्तु, इतः आरभ्य अग्रे वयं पठिष्यामः। लिटि प्रथमपुरुषस्य द्विवचने विशेषं पश्यन्तः अग्रे गमिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च
तत्र जुहोत्यादिप्रकरणस्य अस्य प्रथमः एषः पाठः अस्माकं सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।